यस्मिन् जगत् सर्वमिदं विभाति यश्चाप्यनन्यः सकलप्रपञ्चात् तिलेषु तैलोपममास्थितं त्वां श्रीचन्द्रमौलीश्वरमाश्रयामः यस्मिन् जगत् सर्वमिदं विभाति यश्चाप्यनन्यः सकलप्रपञ्चात् तिलेषु तैलोपममास्थितं त्वां श्रीचन्द्रमौलीश्वरमाश्रयामः अणोरणीयान् महतो महीयान् आत्मा गुहायान् निहितोऽस्य जन्तोस्त्वां सर्वभूत स्थितमात्मरूपं श्रीचन्द्रमौलीश्वरमाश्रयामः अणोरणीयान् महतो महीयान् आत्मा गुहायान् निहितोऽस्य जन्तोस्त्वां सर्वभूत स्थितमात्मरूपं श्रीचन्द्रमौलीश्वरमाश्रयामः श्रीचन्द्रमौलीश्वरमाश्रयामः यः सर्वसाक्षी तमसः परस्ताद् विभाति सर्वं किल यस्य भासा त्वामागमान्तैरपि दुर्निरूपं श्रीचन्द्रमौलीश्वरमाश्रयामः यः सर्वसाक्षी तमसः परस्ताद् विभाति सर्वं किल यस्य भासा त्वामागमान्तैरपि दुर्निरूपं श्रीचन्द्रमौलीश्वरमाश्रयामः श्रीचन्द्रमौली